संस्कृतसंवादः। नमो नमः मित्राणि। भगवद्गीतायाः 12 कण्ठस्थीकृतः उत 15 कण्ठस्थीकृतः वा सम्पूर्णा भगवद्गीता कठिनं भासते वा? अलं चिन्तया। अद्यतन पॉडकास्ट मध्ये अस्माभिः सह अस्ति सहना भगिनी, यया सम्पूर्णा गीता कण्ठस्थीकृता। सहना भगिनी मैसूर नगरे वसति, तथा च सा संस्कृतभारत्याः कार्यकर्त्री अस्ति। संस्कृतभाषायाः पठनं पाठनं तेन सह इदानीं भगवद्गीतायाः अपि पाठनं सा कुर्वती अस्ति। सद्यः एव भगिन्या भगवद्गीतायाः परीक्षा दत्ता, यत्र सा सुवर्णपदकं प्राप्तवती। जानीमः तर्हि तया सम्पूर्णा भगवद्गीता कथं कण्ठस्थीकृता इति। नमस्ते भगिनी, सर्वप्रथम अस्माकं पॉडकास्ट मध्ये भवत्याः स्वागतम्। 700 श्लोकानां कण्ठस्थीकरणं भवत्या कृतं। कियान् कालः स्वीकृतः? धन्यवादाः अवकाशाय। यदा अहं सप्तवर्षीया आसं तदा एव मम माता प्रथमः अध्यायः ध्यानश्लोकञ्च पाठितवती। अनन्तरं 2018 मध्ये मम संस्कृतपठनाभ्यासः आरब्धः। तदानीम् अहमेव किञ्चित् अभ्यासं कृतवती, अनन्तरं छात्राणां कृते अपि पाठनं कृतवती। वर्षद्वयात् पूर्वं मम सख्याः इत्युक्ते पङ्कजवल्ली भगिन्याः साहाय्येन गीताजयन्ती समये प्रतिवर्षं सम्पूर्णगीतायाः पारायणं कृतवती। तदानीं दत्तपीठस्य विषये ज्ञातवती अहम्। तत्र सामान्यतः एकवर्षपर्यन्तं सद्यस्कमाध्यमेन कक्षां गत्वा कण्ठस्थीकरणं करणीयं भवति। किन्तु अहम् अन्तिममासत्रयेषु सम्पूर्णतया तत्र गत्वा कण्ठस्थीकरणं कृतवती भगिनी। एवं, किन्तु भगवद्गीतायाः पठनाभ्यासाय भवती प्रेरणां कुतः प्राप्तवती? अथवा जीवनस्य कश्चन विशेषः क्षणः आसीत् वा, यः भगवद्गीतायाः मार्गे भवत्यै प्रेरणां दत्तवान्? भगवद्गीतायाः अध्ययनं बाल्यकाले एव आरब्धम्। वस्तुतः मम माता बीजरूपेण प्रेरणां दत्तवती। इदानीं सच्चिदानन्दमहोदयस्य अनुग्रहेण तथा च मम अध्यापिका सरस्वती माता तया द्वारा सम्पूर्णभगवद्गीतायाः कण्ठस्थीकरणम् अहं कृतवती। अपि च मम सखी गतवर्षे शृङ्गेर्यां भगवद्गीतापरीक्षाम् उत्तीर्णवती आसीत्। ततः अहं प्रेरणां प्राप्तवती। अपि च मम बाल्यकाले यद् बहु प्रेरणां ददाति तादृशचलचित्रम् अहं चलचित्रं मन्दिरं गत्वा पश्यामि स्म। रात्रौ गृहम् आगत्य अहमपि नायकः यथा प्रसिद्धः अभवत् तादृशी प्रसिद्धा भविष्यामि इत्यादि सर्वमपि चिन्तयामि स्म। किन्तु यदा अहं BBM समापितवती तदा एव विवाहः जातः, पत्युः गृहं गतवती। तदानीम् एतत् सर्वं स्थगितम्। विवाहोत्तरं पिरमिड् स्पिरिचुवल् सोसैटी द्वारा पुनः ध्यानं कर्तुम् अहम् आरब्धवती। तस्य संस्थापकः आसीत् मम आध्यात्मिकगुरुः ब्रह्मर्षि डॉक्टर पत्रिजि। तस्य ध्वनिमुद्राणि बहुवारं शृणोमि स्म। भगवद्गीतायाः विषये महोदयस्य पुस्तकमपि पठितवती। तत्र गीता इत्युक्ते रेखा इति तैः उक्तम्। वयं कथं रेखां स्थापयित्वा गीतायाः अनुसारं जीवने चलामः तदा प्रतिनित्यं कल्याणमेव भवति इति अवगतवन्तः। अपि च तैः उक्तं we create our own realities, our today is based on our past, our tomorrow will be based on our today's activity. एतादृशानि वचनानि मम कृते प्रेरणारूपेण प्राप्तानि इति वक्तुमिच्छामि भगिनी। एवं, तर्हि स्पर्धायाः कृते भवती प्रतिदिनं कथम् अभ्यासं करोति स्म? अथवा श्लोकस्मरणपरीक्षायाः कृते कथं सज्जतां कृतवती? एतस्याः परीक्षायाः सिद्धता वर्षं यावत् प्रचलति। किन्तु कतिचन जनाः वर्षद्वयमपि सज्जतां कुर्वन्ति। अनिवार्यता आसीत् इति कारणेन अहं मासत्रये एव सज्जतां कृतवती। प्रतिदिनं 24/7 स्वप्ने अपि केवलं गीतायाः श्रवणं रटनमेव आसीत्। सम्पूर्णगीतां दृष्ट्वा द्विवारं वा त्रिवारं पठनं। मित्रं तथा च शिक्षिका मम अभ्यासरूपेण परीक्षां स्वीकुर्वन्तः आसन्। इदं सर्वं प्रचलत् आसीत्। भवती इदानीमेव उक्तवती यत् गीतायाः श्रवणं रटनं करणीयमासीदिति। तत्रैव
श्लोकानां स्मरणाय कापि विशेषपद्धतिः उपयुज्यते वा? लोकानां स्मरणाय विशेषपद्धतिः इत्युक्ते वारं वारं पठनं, स्मरणं, श्रवणम् एव मुख्या पद्धतिः। किन्तु वयं यदा पदस्य अर्थं ज्ञात्वा कण्ठस्थीकरणं कुर्मः चेत् तदा सर्वं दृढतया मनसि तिष्ठति। तदुपरि श्रद्धा, भक्तिः, विश्वासः च आवश्यकः एव भगिनि। कस्यापि श्लोकस्य वा अध्यायस्य स्मरणं वा कण्ठस्थीकरणं भवत्याः कृते अत्यधिकं कठिनमिति अभासत वा? अत्यधिकं कठिनम् इत्युक्ते मम कृते 18 किमर्थमित्युक्ते मम कृते अत्यल्पसमयः आसीत् खलु। अतः तत्र 18 अधिका जटिलता वर्तते। परन्तु किमपि क्लू-रूपेण संस्थाप्य अवलोकनं कुर्मः चेत् किमपि न असाध्यं भवति। कृष्णः एव उक्तवान् खलु, अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते इति। आम्, सत्यमेव अस्ति तत्। एवमेव भगवद्गीतायाः कोऽपि अध्यायः वा श्लोकः भवत्याः मनसि अत्यन्तस्पर्शं करोति इति अस्ति वा? अस्ति चेत् तस्य कारणं किम्? एकः श्लोकः न, सम्पूर्णभगवद्गीता इत्युक्ते मम प्रियविषयः। एकैकस्य श्लोकस्य अर्थः तु मह्यं बहु रोचते। किमर्थमित्युक्ते कृष्णः तत्र सर्वं सूचितवान्। कोऽपि विषयः त्यक्तः इत्येव नास्ति। अपि च भगवद्गीता गातुं सम्यक् भवति। अहं तु बहु इच्छामि। विशेषतया तत्र त्रिष्टुप् छन्दसि ये श्लोकाः सन्ति तान् गातुमपि परमानन्दः इत्येव वदामि। यथा गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् तादृशं सम्यक् भवति। सम्यक् गायामः चेत् सम्यक् भवति। इदानीं छन्दस्य विषये भवती उक्तवती। छन्दानुगुणमपि भिन्नभिन्नरीत्या श्लोकस्य पठनं भवति। तर्हि तत्र उच्चारणं, विरामः, पुनः सङ्गीतं च इत्येतेषां नियमाः कीदृशाः आसन्? ये संस्कृतभाषां जानन्ति ते उच्चारणविषयः जानन्ति एव। सकलं शकलं मा भूत्, स्वजनं श्वजनं सकृत् शकृत् इति। स्वजनं हि कथं हत्वा इति वक्तव्यं खलु। अत्र यदि वयं स्वजनस्य स्थाने श्वजनम् इति वदामः चेत् अर्थः विपरिणमति। अतः दीर्घाः, ह्रस्वाः वा, अल्पप्राणाः, महाप्राणाः सर्वं यथा अस्ति तथैव भवेत्। पुनः विरामस्य विषयः इत्युक्ते शक्त्यानुसारः। यदा पादसमाप्तिः अस्ति तदा विरामः दातुं शक्यते। पादद्वयानन्तरमपि शक्यते। यथा धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। अथवा सम्पूर्णश्लोकम् एकवारं श्वासं स्वीकृत्यापि वक्तुं शक्यते। यथा धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय अपि शक्यते। अपि च स्वरद्वयं यदा एकस्य पार्श्वे एकः अस्ति तत्र विरामः भवति। यथा अर्जुन उवाच तत्र नकारस्य अनन्तरं स्वरः अस्ति। उवाच इत्यत्र प्रथमः अक्षरमस्ति उकारः। अतः अर्जुन उवाच इति भवति। यत्र द्वित्वम् अस्ति तस्य उच्चारणं कुर्मः चेत् श्रोतुं सम्यक् भवति। यथा भीष्मद्रोणप्रमुखतः तादृशं। नो चेत् भीष्मद्रोणप्रमुखतः इति वदामः चेत् सम्यक् न भवति श्रोतुम्। अपि च अनुस्वारस्य नियमाः इत्यादि सर्वं ज्ञात्वा अभ्यासं कुर्मः चेत् तृप्तिः भवति इति मम अभिप्रायः भगिनि। सत्यमेव। इदानीं स्पर्धायां भागग्रहणसमये
कीदृश अनुभवः आसीत्? भीतिः वा आत्मविश्वासः किम् आसीत् मनसि तस्मिन् समये? द्वयमपि। भीतिः, आत्मविश्वासः। यथा इन्ट्यूषन् इति एकम् अस्ति खलु, तद् स्वीकुर्मः चेत् आत्मविश्वासः तमनुसरति, तेन जयं प्राप्नुमः। श्लोकेषु एव द्रष्टुं शक्यते खलु, सात्विकगुणानां विषये तत् अवलम्ब्य अहम् अभ्यासं कृतवती आसं दृढतया। किन्तु चञ्चलं हि मनः कृष्ण इति अर्जुनः उक्तवान् किल, तादृशी अपि परिस्थितिः बहुवारम् आगता। सहपाठिनः सर्वे सम्यक् परीक्षां यच्छन्ति चेत् भीतिः। तस्मिन् समये मम पतिः, कुटुम्बजनाः, शिक्षिका सरस्वती भगिनी अपि च गीता भगिनी, मित्राणि प्रत्येकतया रूपा भगिनी इति मम छात्रस्य माता, सा प्रतिदिनं परीक्षां स्वीकृतवती, अपि च प्रोत्साहं दत्तवती, अपि च मम मित्राणि दिनेश महोदयः, शशाङ्क महोदय, पद्मश्री भगिनी सर्वे अत्यधिकं साहाय्यं कृतवन्तः। तेषां कृते भूरि भूरि धन्यवादान् समर्पयितुम् इच्छामि। अपि च मम पुत्रः, सः श्लोकान् पृच्छन् आसीत्। वस्तुतः सः इदानीं सप्तवर्षीयः, ओ एवं वा? किन्तु सोऽपि द्वादशोऽध्यायं कण्ठस्थीकृतवान्। अधुना प्रथमोऽध्यायस्य अभ्यासे निरतः अस्ति। उत्तममेव। तेन न केवलं गीतायाः श्लोकाः 50 नित्यश्लोकाः कण्ठस्थीकृताः, अपि च अष्टाध्यायीसूत्राणि अपि कुर्वन् अस्ति। सद्यः एव सः व्योमा ल्याब्स् मध्ये एकवर्षस्य संस्कृतवर्गमपि समापितवान्। अग्रिमः प्रश्नः अस्ति, अस्यां परीक्षायां निर्णायकाः केन प्रकारेण मूल्याङ्कनं कृतवन्तः? मूल्याङ्कनस्य विषये प्रथमः मुख्यः विषयः भवति नेत्रनिमीलनं। परीक्षासमये केनापि कारणेन नेत्रम् उद्घाटयामः चेत् पण्डिताः डिस्क्वालिफै कुर्वन्ति। पुनः अग्रिमवर्षे सा परीक्षा पुनः दातव्या भवति। नियमः केवलं दत्तपीठस्य परीक्षायाः विषये, किन्तु सर्वत्र अस्माकम् उच्चारणं तु पश्यन्ति एव। स्मरणशक्तिः अपि पश्यन्ति। प्रत्येकस्मिन् श्लोकस्य प्रथमः पादः पृच्छन्ति, अनुक्षणं वदति वा न वा इति गणयन्ति। एतादृश अंशाः सन्ति तत्र। पुनः पण्डिताः यत् इच्छन्ति तत् ते पृच्छन्ति। प्रथमाध्यायस्य अनन्तरं द्वितीयोऽध्यायः, एवं क्रमेण एव गच्छन्ति। तेन साहाय्यं भवति इति वक्तुं शक्नोमि। भवत्याः दृढप्रयत्नस्य फलं भवती प्राप्तवती स्वर्णपदकरूपेण। तदानीं किं मनसि आगतम्? सामान्यतः यदा दुःखं भवति तदा अहं किञ्चित् रुदामि, त्यजामि च। अन्यथा यत्किमपि वा प्रसङ्गः भवतु, मम मनसि किमपि न भवति, सर्वदा शून्यमेव। येन केनापि रूपेण अहं सर्वदा बेटर्मेण्ट् फार् लैफ् अन्वेषयामि। बाल्ये बहु इच्छा आसीत् टु टच् द स्कै इति। अधुना सर्वं साधयितुम् अवकाशः अस्ति इति तृप्तिः। मम स्वप्नप्रपञ्चे वन् आफ् द फस्ट् मैल्स्टोन् इत्येव वदामि। अग्रे एवमेव गन्तुमिच्छामि। तावदेव। सम्यकेव भगिनी। तर्हि इदानीम् आरम्भकर्तृभ्यः किमपि सन्देशं दातुम् इच्छति वा, ये भगवद्गीताम् अग्रे कण्ठस्थीकर्तुम् इच्छन्ति? अत्र मम कृते अपि पूर्वं विश्वासः न आसीदेव। यदा अहं केएस्युतः साहित्यपरीक्षां स्वीकृतवती, तदा मम गुरुः अनन्तकृष्णमहोदयस्य साहाय्येन किञ्चित् अमरकोशं कण्ठस्थीकरणं कृतवती। तदा एव अहं ज्ञातवती, नाम मम कृते रियलैसेशन् अभवत्, ओके, अहमपि कर्तुं शक्नोमि इति। तेन कारणेन अहं भगवद्गीतायाः कण्ठस्थीकरणं कृतवती। अतः महोदयस्य कृते अपि धन्यवादान् समर्पयितुम् इच्छामि। तथैव निश्चयेन सर्वैः कण्ठस्थीकरणीया एव भगवद्गीता। अस्माकं वयः कियतिति न चिन्तनीयं। बालाः वा भवन्तु, ज्येष्ठाः वा भवन्तु, सर्वे समर्थाः सन्ति। पोषकाणां कृते मम प्रार्थना इत्युक्ते, बालाः बहु अल्पसमये पठितुं समर्थाः भवन्ति। बाल्यकाले यत् पठितं तद् आजीवनं न विस्मरान्ते ते।
पुनः तेषां वैयक्तिकजीवने अपि सर्वोपकारकी भवति एषा भगवद्गीता। अपि च अस्माकं भारतवर्षस्य रक्षणार्थं ते पठेयुः। कष्टं भवति चेदपि कृपया सर्वे पठन्तु, पाठयन्तु इति निवेदयामि। पुनः अहमपि प्रायः 40 छात्राणां कृते भगवद्गीतायाः पाठनं कृतवती, अधुनापि कुर्वती अस्मि। अस्मिन् वर्षे मम 10 छात्राः परीक्षां दास्यन्ति तत्र दत्तपीठे एव। अतः अहं वदामि, इच्छाशक्तेः सह निरन्तरतया अभ्यासं कुर्मः चेत् असाध्यमिति नास्ति एव। यथा शिक्षिका वदति, मार्गदर्शयति, तथा एव भवामः चेत् अस्माकं मार्गः सुलभः इति वदामि। अत्र दत्तपीठे कार्यकर्तॄणाम् इत्युक्ते शिक्षकाणां सहन अपार एव। सागरः यथा विशालः अस्ति तथा ते सर्वे सहनमूर्तयः एव। तेषां सङ्कल्पशक्तिः, पाठनविधानः, पुनः शिष्याणां कृते साहाय्यम्, एवं सर्वं यत्र कुत्रापि न दृश्यते एव। अतः निवेदयामि, सर्वे कण्ठस्थीकरणं कुर्वन्तु इति मम प्रार्थना। निश्चयेन अस्मासु अपि कोऽपि यदि एतादृशी परीक्षां दातुम् इच्छन्ति तर्हि तस्य सम्पूर्णं विवरणम् इत्युक्ते इन्फार्मेशन् डिस्क्रिप्शन् बाक्स् मध्ये भवति एव। तर्हि भगिनी, भवती भवत्याः अमूल्यसमयं दत्त्वा अस्माकं कृते मार्गदर्शनं कृतवती, तदर्थं धन्यवादाः। तर्हि मित्राणि, अद्यतन पाड्कास्ट् कथम् आसीत्? यदि इष्टवन्तः तर्हि लैक् कुर्वन्तु, शेर् कुर्वन्तु, तथा च भगवद्गीतायाः कति अध्यायान् भवन्तः कण्ठस्थीकृतवन्तः इति अपि अवश्यं कामेण्ट् कुर्वन्तु। मिलामः तर्हि अग्रिम पाड्कास्ट् मध्ये, किन्तु ततः पूर्वम् अस्माकं चानल् सब्स्क्रैब् कर्तुं मा विस्मरन्तु।